नमस्ते। समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। षष्टि ऊर्ध्ववयस्कानां पुनरधिवासाः क्षेमप्रवर्तनाश्च दृढीकर्तुं केरळसर्वकारेण राज्ये वयोजन आयोगः रूपीकृतः अस्ति। अध्यक्षः अभिभूय 5 अङ्गानि आयोगे सन्ति। भूतपूर्व राज्यसभांगम श्री के सोमप्रसाद एव अध्यक्षपदे आगतः अस्ति। श्री अमरविल रामकृष्णन के नंबूदिरी एम राधा प्रोफेसर लोपस मात्यु च इतराणि अंगानि सन्ति। किफ्बी पद्धत्याम् अंतर्भावित वयनाड कोळिकोड तुरंगमार्गस्य 34,100 कोटी रूप्यकाणि व्ययः भविष्यतीति मन्यते। 8.37 किलोमीटर रथ्यायाः 8.1 किलोमीटर युग्मतुरङ्गरूपेण विभावनं कृतमस्ति। वयनाड समाजस्य यात्रादुरितं परिहर्तुमेव विभावनपद्धत्याः आरम्भः रविवारे आरभत। आनक्काम्पोയിൽ कल्लाडि मेप्पाडि भूगर्भ रथ्यापद्धत्याः पारिस्थितिक अनुमतिः लभ्यस्य पश्चात्तले एव निर्माणप्रवर्तनानि सक्रियरूपेण आरभते। रथ्यायाः निर्वहणसङ्घः कोङ्कण रेलयान कॉर्पोरेशन लिमिटेड भवति। कोळिकोड वयनाड जिल्लायाः 33 हेक्टर भूमिः एतदर्थं सम्पादितवन्तश्च। धन्यवादः।